काशीपञ्चकं मनोनिवृत्तिः परमोपशान्तिः सा तीर्थवर्या मणिकर्णिका च ज्ञानप्रवाह विमलाधिगङ्गा सा काशिकाहं निजबोधरूपा यस्यामिदं कल्पितमिन्द्रजालं चराचरं भाति मनोविलासं सच्चित्सुखैका परमात्मरूपा सा काशिकाहं निजबोधरूपा कोशेषु पञ्चस्वधीराजमाना बुद्धिर्भवानी प्रतिदेहगेहं साक्षी शिवः सर्वगतोऽन्तरात्मा सा काशिकाहं निजबोधरूपा काश्यां हि काशिते काशी काशी सर्वप्रकाशिका सा काशी विदिता येन तेन प्राप्ता हि काशिका काशीक्षेत्रं शरीरं त्रिभुवनजननी व्यापिनी ज्ञानगंगा भक्ति श्रद्धा गयेयं निजगुरु चरणध्यानयोगः प्रयागः विश्वेशोऽयं तुरीयः सकलजनमनः साक्षी भूतोऽन्तरात्मा देहे सर्वं मदीये यदि मनस्तीर्थमन्यत् किमस्ति इति श्रीमत्परमहंसपरिव्राजकाचार्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ काशीपञ्चकम्।